व्यञ्जनसन्धीनाम् अध्ययने जष्ट्वं तथा च द्वितीयायां पङ्क्तौ विद्यमानानि सर्वाणि अपि कार्याणि अस्माभिः दृष्टानि, तृतीयायां पङ्क्तौ विद्यमानानि कार्याणि तेनैव क्रमेण करणीयानि इति नियमः अपि दृष्टः। तत्र आदौ प्रथमं कार्यं तुगागमः। इदं कार्यं वैकल्पिकम् अस्ति इति दृष्ट्वा तुगागमस्य नियमः अस्माभिः दृष्टः। इदानीम् अग्रे सरामः। तुगागमाद् अनन्तरम् अस्माभिः चिन्तनीयं कार्यम् अस्ति श्चुत्वं नो चेत् ष्टुत्वम्। तत्र श्चुत्वं नो चेत् ष्टुत्वम् इत्यस्य विभागद्वयम् अध्ययनसौलभ्यार्थं कृतमस्ति। प्रथमः नियमः सकारस्य श्चुत्वं नो चेत् ष्टुत्वम्। अत्र नियमः एतादृशः। यदि विसर्गस्य सकारः अस्ति इत्युक्ते विसर्गे परिवर्तनं कृत्वा यदि सकारः सिद्ध्यति, तथा च तस्मात् सकारादनन्तरं द्वितीयस्य पदस्य प्रारम्भे शकारः चकारः नो चेत् छकारः विद्यते चेत् सकारस्य शकारादेशः भवति। इदम् उदाहरणं रामः धनशेते इत्यत्र रामः इति विसर्गस्य आदौ सकारः, सकारादनन्तरम् इदानीं शकारः अस्ति, अतः सकारस्य शकारः भवति रामशेते। द्वितीयमुदाहरणं मुनिः चलति। मुनिः इत्यस्य विसर्गस्य सकारः मुनिश्चलति, सकारस्य श्चुत्वे कृते शकारः मुनिश्चलति। तृतीयमुदाहरणं साधोः छत्रम्। विसर्गस्य सकारादेशे कृते साधोश्छत्रम्, सकारस्य श्चुत्वेन शकारादेशे कृते साधोश्छत्रम्। अनेन प्रकारेण विसर्गात् निर्मितः यः शकारः तस्मादनन्तरं शकार चकार छकाराः विद्यन्ते चेत् सकारस्य शकारादेशः भवति। अत्र कश्चन अन्यः लघुविषयः अस्ति। यदि द्वितीयस्य पदस्य प्रारम्भे शकारः विद्यते तर्हि विसर्गस्य सकारादेशः स्वयं वैकल्पिकः अस्ति। इत्युक्ते रामः धनशेते इत्यस्यां स्थितौ संहितायां सत्याम् अपि विसर्गः तादृशः एव स्थातुं शक्नोति। परन्तु यदि विसर्गस्य सकारादेशः क्रियते तर्हि तत्र अग्रे श्चुत्वं करणीयमेव। श्चुत्वं वैकल्पिकं नास्ति। विसर्गस्य सकारे परिवर्तनं वैकल्पिकमस्ति, परन्तु सः हल् सन्धेः विषयः नास्ति, सः विसर्गसन्धेः विषयः अस्ति। विसर्गसन्धेः वीडियो मध्ये सः विषयः पृथग् रूपेण मया पूर्वमेव पाठितः वर्तते। अनेन प्रकारेण सकारस्य शकारे चकारे नो चेत् छकारे परे षत्वं भवति इति श्चुत्वस्य नियमः। द्वितीयः नियमः ष्टुत्वस्य नियमः अस्ति। विसर्गस्य सकारादनन्तरं षकारः नो चेत् टकारः नो चेत् ठकारः विद्यते चेत् सकारस्य षकारादेशः भवति। यथा बालः धनषष्ठः इत्यत्र विसर्गस्य सकारादेशे कृते बालषष्ठः, अग्रे सकारस्य षकारे कृते बालषष्ठः। उच्चैः धनटीकते इत्यत्र विसर्गस्य सकारादेशे कृते उच्चैस्टीकते, सकारस्य षत्वे कृते उच्चैष्टीकते। तृतीयमुदाहरणम् अन्तः धनठकारः। विसर्गस्य स्थाने सत्वे कृते अन्तस्ठकारः, अग्रे सकारस्य स्थाने षत्वे कृते अन्तष्ठकारः। अत्रापि अग्रे षकारः अस्ति चेत् विसर्गस्य सकारे परिवर्तनं वैकल्पिकमस्ति, परन्तु सः हल् सन्धेः विषयः न, सः विसर्गसन्धेः विषयः।
अतः तस्य इदानीं चिन्तनं मास्तु। सकारस्य शकारे तथा च षकारे परिवर्तनम् इदमेव हल्सन्धेः विषये चिन्तनं करणीयम्। अस्यैव श्चुत्वं तथा च ष्टुत्वम् इति नाम दीयते। सकारस्य शकारे परिवर्तनं श्चुत्वम् इति, सकारस्य षकारे परिवर्तनं ष्टुत्वम् इति। अयं श्चुत्वस्य तथा च ष्टुत्वस्य प्रथमः नियमः अस्ति।